ओम अग्निन्नरो दीधिभिरण्योर्हस्तच्युतिजनयन्त प्रशस्तम् दूरे दृशं गृहपतिमथर्युं तमग्निमस्ते वसवो निरण्वन्थ सुप्रतिचक्षमवसे कुतश्चिल् दक्षायो योदम आसनित्या प्रेद्धो अग्ने दीदिः पुरो नो यस्रया सूर्म्याय विष्ठा त्वां शश्वन्त उपयन्ति वाजा प्रतेः अग्नयोऽग्निभ्यो वरन्निः सुवीरासशोषुचन्दद्युमन्दा यत्रा नरः समासते सुजाताः दानो अग्ने धिया रयिं सुवीरं स्वपत्यं सहस्य प्रशस्तम् नयं या वा तरति या तु मावान् उपयमेति युवतिः सुदक्षं दोषावस्तोर्यः विष्मति घृताची उपस्वैनमरमतिर्वसूयुः विश्वा अग्नेपदहारातीर्येभिस्तपोभिरदहो जरूथम् प्रनिस्वरं चातयः स्वामी वाहम् आयस्ते अग्न इधतेः अनीकं वसिष्ठशुक्रदीदिवा पावकः उतो न एभिस्तवथैरिह स्याः वियेते अग्नेभेजिरेः अनीकं मर्ता नरा पित्र्या सह पुरुत्राः उतो न एभिः सुमना इह स्याः इमे नरो वृत्रहत्येषु शूरा विश्वा अदेवीरभिसन्तु मायाः ये मे मेधियं पनयन्त प्रशस्ताम् माशूने अग्ने निषदामनृणां मा शेषसो वीरता परित्वाः प्रजावतीषु दुर्यासु दुर्याः यमश्वी नित्यमुपयाति यज्ञं प्रजावन्तं स्वपत्यं क्षयन्नः स्वजन्मना शेषसा वा वृधानम् पाहि नो अग्ने रक्षसो अजुष्टाल् पाहि धूर्तेररुषोः अघायोः त्वायुजा पृतनायूरभिष्यां सेदग्निरग्निरत्यस्त्वन्यान्यत्र वाजीतनयो वीलुपाणि सहस्रपाथाः अक्षरा समेति सेदग्निर्यो वनुष्यतो निपाति समेद्धारमंहस उरुष्याल् सुजाता सा परिचरन्ति वीराः अयं सोः अग्निराहुतः पुरुत्रायमीशानः समिदिन्धेह विष्मान् परियमेहेत्यध्वरेषु होताः त्वेः अग्न आहवनानि भूरीशानास आयुः यामनित्याः उभा कृण्वन्तो वहतु मियेधेः इमोः अग्ने वीततमानि हव्याजस्रो वक्षिदेवतातिमच्छा प्रतिन ईं सुरभीणि व्यन्तुः
मानो अग्ने वीरते परादा दुर्पाससे मतये मानो अस्यै मानः क्षुधे मा रक्षस ऋतावो मानो दमे मावन आयुहूर्थाः नूमे ब्रह्माण्यग्न उच्छशाधि त्वन्देवमघवद्भ्यः सुषूदाः रातौ स्यामो भयास आते यूयं पात स्वस्तिभिः सदा नः त्वमग्ने सुहवो रण्वसन्दृक् सुदीति सूनो सहसो दिदीः मात्वे सचातनये नित्य आधं मा वीरो अस्मन्नर्यो विदासील मानो अग्ने दुर्भृतये स चैषु देवेद्धेष्वग्निषु प्रवोचः मा ते अस्मान् दुर्मतयो भ्रमाच्चिद्देवस्य सूनो सहसो नशन्ताः समर्थो अग्नेः स्वनीकरे वानमर्त्येय आयुहोति हव्यम् स देवता वसुवनिन्दधातियं सूरिरर्थि पृच्छमान एति महो नो अग्ने सुवितस्य विद्वान्रयिं सूरिभ्य आवह बृहन्तम् येन वयं सहसा वन्मदे मा वीक्षिता स आयुषा सुवीराः नूमे ब्रह्माण्यग्न उच्छशाधि त्वन्देवमघवद्भ्यः सुषूदाः रातौ स्यामो भयास आते यूयं पात स्वस्तिभिः सदा नः।